अथ 2षष्टितमः सर्गः। तानुवाच हरिश्रेष्ठो हनूमान् वानरर्षभः। अव्यग्रमनसो यूयम् मधुसेवत वानराः। अहमावर्जयिष्यामि युष्माकम् परिपन्थिनः। श्रुत्वा हनूमतो वाक्यम् हरीणाम् प्रवरोऽङ्गदः। प्रत्युवाच प्रसन्नात्मा पिबन्तु हरयो मधु। अवश्यम् कृतकार्यस्य वाक्यम् हनुमतो मया। अकार्यमपि कर्तव्यम् किमङ्गम् पुनरीदृशम्। अङ्गदस्य मुखात् श्रुत्वा वचनम् वानरर्षभाः। साधु साध्विति सम्भृष्टा वानराः प्रत्यपूजयन्। पूजयित्वाङ्गदम् सर्वे वानरा वानरर्षभम्। जग्मुर्मधुवनम् यत्र नदी वेग इव द्रुमम्। ते प्रविष्टा मधुवनम् बालानाक्रम्य शक्तितः। अतिसर्गाच्च पटवो दृष्ट्वा श्रुत्वा च मैथिलीम्। तपुः सर्वे मधु तदा रसवत्फलमाददुः। उत्पत्य च ततः सर्वे वनपालान् समागतान्। ते ताडयन्तः शतशः सक्ता मधुवने तदा। मधूनि द्रोणमात्राणि बाहुभिः परिगृह्यते। पिबन्ति कपयः केचित् सङ्घषस्तत्र हृष्टवत्। घ्नन्ति स्म सहिताः सर्वे भक्षयन्ति तथा परे। केचित् पीत्वापविध्यन्ति मधूनि मधुपिङ्गलाः। मधूच्छिष्टेन केचिच्च जघ्रुरन्योन्यमुत्कटाः। अपरे वृक्षमूलेषु शाखा गृह्य व्यवस्थिताः। अत्यर्थम् च मदग्लानाः पर्णान्यास्तीर्यशेरते। उन्मत्तवेगाः प्लवगा मधुमत्ताश्च हृष्टवत्। क्षिपन्त्यपि तथान्योन्यम् स्खलन्ति च तथा परे। केचित् क्ष्वेडान् प्रकुर्वन्ति केचित् कूजन्ति हृष्टवत्। हरयो मधुना मत्ताः केचित् सुप्ता महीतले। धृष्टाः केचिद्धसन्त्यन्ये केचित् कुर्वन्ति चेतरत्। कृत्वा केचिद्वदन्त्यन्ये केचिद्बुध्यन्ति चेतरत्। येऽप्यत्र मधुपालाः स्युः प्रेष्यादधिमुखस्य तु। तेऽपि तैर्वानरैर्भीमैः प्रतिषिद्धादिशो गताः। जानुभिश्च प्रघृष्टाश्च देवमार्गम् च दर्शिताः। अब्रुवन् परमोद्विग्ना गत्वा दधिमुखम् वचः। हनूमता दत्तवरैर्हतम् मधुवनम् बलात्। वयम् च जानुभिर्घृष्टा देवमार्गम् च दर्शिताः। तदा दधिमुखः क्रुद्धो वनपस्तत्र वानरः। हतम् मधुवनम् श्रुत्वा सान्त्वयामास तान् हरीन्। एता गच्छत गच्छामो वानरानतिदर्पितान्। बलेनावारयिष्यामि प्रभुञ्जानान् मधूत्तमम्। श्रुत्वा दधिमुखस्येदम् वचनम् वानरर्षभाः। पुनर्वीरा मधुवनम् तेनैव सहिता ययुः। मध्ये चैषाम् दधिमुखः सुप्रगृह्य महातरुम्। समभ्यधावन् वेगेन सर्वे ते च प्लवङ्गमाः। ते शिलाः पादपांश्चैव पाषाणानपि वानराः। गृहीत्वाभ्यागमन् क्रुद्धा यत्र ते कपिकुञ्जराः। बलान्निवारयन्तश्च आसे दुर्हरयो हरीन्। सन्दष्टौष्ठपुटाः क्रुद्धा भर्त्सयन्तो मुहुर्मुहुः। अथ दृष्ट्वा दधिमुखम् क्रुद्धम् वानरपुङ्गवाः। अभ्यधावन्त वेगेन हनुमत्प्रमुखास्तदा। सवृक्षम् तम् महाबाहुमापतन्तम् महाबलम्। वेगवन्तम् विजग्राह बाहुभ्याम् कुपितोऽङ्गदः। मदान्धो न कृपाञ्चक्रे आर्यकोऽयम् ममेति सः। अथैनम् निष्पिपेषाशु वेगेन वसुधातले। स भग्नबाहूरुमुखो विह्वलः शोणितोक्षितः। प्रमुमोह महावीरो मुहूर्तम् कपिकुञ्जरः। स कथञ्चिद्विमुक्तस्तैर्वानरैर्वानरर्षभः। उवाचैकान्तमागत्य स्वान् भृत्यान् समुपागतान्। एता गच्छत गच्छामो भर्तानो यत्र वानरः। सुग्रीवो विपुलग्रीवः सह रामेण तिष्ठति। सर्वम् चैवाङ्गदे दोषम् श्रावयिष्याम पार्थिवे। अमर्षीवचनम् श्रुत्वा घातयिष्यति वानरान्। इष्टम् मधुवनम् ह्येतत् सुग्रीवस्य महात्मनः।
पितृपैतामहम् दिव्यम् देवैरपि दुरासदम् स वानरानिमान् सर्वान् मधुलुब्धान् गतायुषः घातयिष्यति दण्डेन सुग्रीवः स सुहृज्जनान् वध्याह्येते दुरात्मानो नृपाज्ञापरिपन्थिनः अमर्षप्रभवो रोषः सफलो मे भविष्यति एवमुक्त्वा दधिमुखो वनपालान् महाबलः जगाम सहसोत्पत्य वनपालैः समन्वितः निमेषान्तरमात्रेण स हि प्राप्तो वनालयः सहस्रांशुसुतो धीमान् सुग्रीवो यत्र वानरः रामम् च लक्ष्मणम् चैव दृष्ट्वा सुग्रीवमेव च समप्रतिष्ठाम् जगतीमाकाशान्निपपातः स निपत्य महावीरः सर्वैस्तैः परिवारितः हरिर्दधिमुखः पालैः पालानाम् परमेश्वरः स दीनवदनो भूत्वा कृत्वा शिरसि चाञ्जलिम् सुग्रीवस्याशुतौ मूर्ध्ना चरणौ प्रत्यपीडयत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 62तमः सर्गः।